श्रीमन्नारायणीयम् अथ तृतीयस्कन्धः अष्टमं दशकं नैमित्तिकप्रलयः नाभिकमलाद् ब्रह्मण आविर्भावः च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत् एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताच्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलय माहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राक्ब्राह्मकल्पजनुषाञ्च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्धमधुना स्ववयोर्धरूपम् एकं परार्थमतिवृत्य हि वर्ततेऽसौ तत्रान्तररात्रि जनितान् कथयामि भूमन् पश्चात्तिनावतरणे च भवद्विलासान् दिनावसाने च सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलीये जगन्ति च त्वज्जठरं समीयुस्तदेदमेकार्णवमास विश्वम् तवैव वेशे पणिराजिशेषे जलैकशेषे भुवनस्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिः व्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाप्यशक्तिः प्रथमः प्रबुद्धा प्रबोधयत्वां किल विश्वनाथ विभूत्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् ते सेष्व सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददात दृष्टिम् ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्बोरुहकुड्मलन्ते कळेवरात्तोयपथे प्ररूढं बहिर्निरीतं परितस्फुरब्धिः स्वधामभिद्वान्तमलन्यकृन्तत् सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिन् निरुन्धिवातालयवास विष्णो अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिन् निरुन्धिवातालयवास विष्णो अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिन् निरुन्धिवातालयवास विष्णो श्रीहरिये नमः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द गोविन्द
గోవింద గోవింద గోవింద